देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। ऊर्ध्वमूलमदर्शाखामसत्तं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोधं प्रसदासि तस्य शाखा गुणाः प्रवेदा विषयः प्रवादा अधस्ति मूलानि न सन्ततानि परमानुवन्दीनि मनुष्यलोके न रूपमस्येततोपलभ्यते नान्तो न चादीर्ण न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूला मसङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परमार्गतव्यं यस्मिन् गता न निवर्तन्ति भूय त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषात् अध्यात्मनित्या विनिवृत्तकामा ब्रह्मेव मुक्ता सुखदुःखसङ्गैर्गच्छन्ति मूढा पदमव्ययं तत् न तद्भासते सूर्यो न शशाङ्को न पावकः यद्यद्वा न निवर्तन्ति तद्धामो परमं मम ममैवांशो जीवलोके जीवभूतो सनातनः मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्व्याप्नोति यच्चाप्युत्कामतीश्वरो ऋग्वेदानि संयाति वायुर्गन्धानि वासया श्रोत्रं चक्षुषप्रश्नं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उद्यामन्तं सुखं वा पुनितुज्ञानं वा गुणानितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषो यतन्तो योगिनश्चैनं पश्यन्तात्मनि वस्तुतं यतन्तो प्रकृतात्मानो नैनं पश्यन्ति ते सतं यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमस्य यच्चाग्नौ तत्तेजो विधिमामकं गामावृत्य सुभूतानि धारयामि मोदिसां पुष्णामि च शरीरसर्वा सोमो भूत्वा रसात्मको अहं वैश्वानरो भूत्वा प्राणिनां देहमामितं प्राणापानसमायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः समृद्धिर्ज्ञानमपोहनश्च वेदेषु सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमो पुरुषो लोके चर्चाक्षरेव च सरः सर्वाणि भूतानि कुतस्थो अक्षर उच्यते उत्तमः पुरुषोऽस्तन्यो परमात्मेतु दारितं यो लोकुत्रेमाविश्यो विवर्तव्य ईश्वरं यत्माक्षरमतीतोः मत्सराजपितोत्तमम् अतोऽस्मि लोके वेदेषु प्रतितः पुरुषोत्तमं यो मामेवमसम्मूढो जानाति पुरुषोत्तमं सः सर्वे भजति मां सर्वभावेऽनुभारतम् इति गुह्योत्तमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् चित्तचित्तस्य भारत। धन्यवादः।